हरिः ओम पावकानः सरस्वती बाजेभिर्बाजिनेवते यज्ञं विष्णुर्धिया वसुः श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इषणन्निघाणामुम् इघाण सर्वलोकम् इघान शुक्लां ब्रह्म विचार सार परमां आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिका च ददतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजा परिपूर्णार्थे विलेपनार्थे चन्दनं समर्पयामि। त्वाङ्गन्धर्वा अगणौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघदे सोमो राजा विद्वान् निक्ष्मादमुच्यत। विलेपनार्थे चन्दनं समर्पयामि। अक्षन्नमीमदन्तशवप्रिया अधुघत अस्तोघत स्वभानवोऽभिप्राणविष्ठया मतिजो जान्विन्द्रते हरि। चन्दनस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः वर्जेति बाहुञ्जायाहेति परिबाधमानः हस्तग्नोऽभिषवाभ्ययूनान् विद्वान् भूमान् भूमाग्गुसं परिबाध विश्वतः नानापरिमलसौभाग्यद्रव्याणि समर्पयामि। ओघधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजितवरिर्भिरुदाः पारैष्णवः नानाविधपत्रपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।